देवता मंडप आराधना पूजा करिष्ये अक्षर తెలుసుకోండి ఆదిత్యనాగ్రహ దేవతాభ్యో నమః బ్రహ్మాది కలశ దేవతాభ్యో నమః బ్రహ్మాది కలశ దేవతాభ్యో నమః ధ్యాయామి ధ్యానం సమర్పయామి అవాహయామి అవనం సమర్పయామి నవరత్న కచ్చద సింహాసనం సమర్పయామి పాదయోః పాద్యం సమర్పయామి पादयोः राज्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि उद्यानस्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनं समर्पयामि वस्त्र अलङ्करण शोधात्मकं समर्पयामि वस्त्र अलङ्करण शोधात्मकं अक्षरान् समर्पयामि ब्रह्मादि कलश देवताभ्यो नमः ब्रह्मादि कलश देवताभ्यो नमः ब्रह्मादि कलशदेवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि अवाहयामि आवनं समर्पयामि नवरत्न कलशं समर्पयामि पादयोः अर्घ्यं समर्पयामि पादयोः अर्घ्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि उद्यानस्नानं समर्पयामि स्नानानन्तरं शुद्धाचमनं समर्पयामि वस्त्र अलङ्करण शोधात्मकं समर्पयामि वस्त्र अलङ्करण शोधात्मकं समर्पयामि यज्ञविधानान्तरं समर्पयामि गन्धशोभने अलङ्करणार्थं समर्पयामि पुष्पैः पूजयामि ॐ केशवाय नमः नारायणाय नमः रामाय नमः गोविन्दाय नमः कृष्णाय नमः वसुदेवाय नमः त्रिविक्रमाय नमः वामनाय नमः वेदराय नमः ऋषिकेशाय नमः पद्माय नमः दामोदराय नमः श्रीकृष्णाय नमः वासुदेवाय नमः मृत्युंजयाय नमः स्विचादि नवग्रह देवताभ्यो नमः ब्रह्मादि कलश देवताभ्यो नमः चाली नवग्रहदेवताभ्यो नमः ब्रह्मादि कलशदेवताभ्यो नमः लोकमाग्रापयामि नमस्कृतमाग्रह सर्वदेवानां दोपयं प्रददामि लोकमाग्रापयामि साक्षात् व्यपन्दर्शयामि लोकपानान्तरं शुद्ध आचमनं समर्पयामि इति अवसर नारि केळ सकलान् निवेदयामि